अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। ब्रह्मसूत्रभाष्यरत्ने चतुर्थाध्यायस्य द्वितीयपादस्य षष्ठम् अधिकरणं वागादिलयाधिकरणम्। तानि परे तथा ह्याः अविभागो वचनात् इति सूत्रद्वयात्मकम् इदमधिकरणम्। संसारव्यपदेशाधिकरणानन्तरिकमिदमधिकरणम्। अत्र वागादि इन्द्रियाणामपि लयप्रकारः मोक्षावस्थायां शरीरवियोग अवस्थायां प्रमाणानुगुणम् उपपाद्यते। तदादौ अस्य अधिकरणस्य पारायणं पूर्वत्र प्राणेन्द्रियसहितस्य जीवस्य तेजः उपलक्षितेषु भूतेषु लयः उपपादितः। इह तेजः परस्यां देवतायाम् इति श्रूयमाणो यो भूतान्तरसंसृष्टस्य प्राणेन्द्रियसहितजीवयुक्तस्य तेजसः परस्यां देवतायां लयः स किं स्वरूपलयः उत अविभागापत्तिमात्रमिति संशयः। उपादानकारणत्वात् परदेवतायां तस्य स्वरूपलय इत्येव युक्तमिति पूर्वपक्षे प्राप्ते सिद्धान्तयति अविभागः अपृथग्भावापत्तिमात्रम् इति वचनात्। तथा हि तदेव उपपादयति विदुषः उत्क्रान्तिवेलायां विद्यासामर्थ्यात् आविर्भूते परे परदेवतापरपर्यायभूते परब्रह्मणि तानि जीवपरिष्वक्तानि वागादीन्द्रियाणि भूतानि च पृथग्व्यवहार अनर्हतया सम्पद्यन्ते न तु स्वरूपेण लीयन्ते इत्याहुः श्रुतिः तेजः परस्यां देवतायाम् इति। नन्वस्या सम्पत्तिशब्दानुपलम्भात् कथमेवं निर्णीयते इति चेत् तत्र हेतुमाह वचनादिति। तेजः परस्यां देवतायामिति उत्तरवाक्येऽपि वाङ् मनसि सम्पद्यते इति पूर्ववाक्यात् सम्पत्तिशब्दानुषङ्गात् परस्यां देवतायां सम्पद्यते इति संसर्गमात्रवाचकस्य एकस्य सम्पत्तिशब्दस्य अर्थान्तरत्वे प्रमाणाभावाच्च एवं निर्णयः। एवञ्च सति सुषुप्तिप्रलयोः यथान्तर्यामिणा सह सम्पत्त्या उपभोगापगम विश्रामः तथा उत्क्रान्तिवेलायामपि मनः प्रभृतिवत् तस्य वृत्तिलयरूपविश्रामः एव इति तात्पर्यम्। पूर्वस्मिन् अधिकरणे संसारव्यपदेशाधिकरणे प्राणेन्द्रियसहितस्य जीवस्य भूतेषु लयः
ಪ್ರಾಣಮನೂತ್ಕ್ರಾಮಂತಂ ಸರ್ವೇ ಪ್ರಾಣ ಅನೂತ್ಕ್ರಾಮಂತಿ ಇತಿ ಉಪಪಾದನಾತ್. ಭೂತೇಷು ಲಯಃ ಇತಿ ಚೇತ್ ತೇಜ ಉಪಲಕ್ಷಿತೇಷು ಭೂತೇಷು. ತೇಜಸಿ ಲಯಃ ಪ್ರೋಕ್ತಃ. ತೇಜಶ್ಶಬ್ದೇನ ಅನ್ಯೇಷಾಮಪಿ ಭೂತಾನಾಂ ಉಪಲಕ್ಷಣವಿಧಯಾ ಗ್ರಹಣಂ. ಅತಃ ತೇಜೋಪಲಕ್ಷಿತೇಷು ಭೂತೇಷು ಲಯಃ. ಕಸ್ಯ? ಇಂದ್ರಿಯಸಹಿತಸ್ಯ ಜೀವಸ್ಯ, ಸೇಂದ್ರಿಯಸ್ಯ ಜೀವಸ್ಯ. ಕೇವಲಂ ಸೇಂದ್ರಿಯಃ ಜೀವಃ ನ ಅಪಿತು ಪ್ರಾಣಸಹಿತಃ ಸೇಂದ್ರಿಯಃ ಜೀವಃ. ಅತಃ ಪ್ರಾಣೇಂದ್ರಿಯಸಹಿತಸ್ಯ ಜೀವಸ್ಯ ಭೂತೇಷು ಲಯಃ. ತದಗ್ರೆ ಅತ್ರ ತೇಜೋಪಲಕ್ಷಿತೇಷು ಭೂತೇಷು ಲಯಃ ತರ್ಹಿ ತೇಜಃ ನಾಮ ತೇಜೋಪಲಕ್ಷಿತಂ ಭೂತಂ ಪರಸ್ಯಾಂ ದೇವತಾಯಾಂ ಇತ್ಯಸ್ತಿ. ತದಾನೀಂ ಪ್ರಾಣೇಂದ್ರಿಯಸಹಿತಜೀವಯುಕ್ತಸ್ಯ ಚೇತ್ ತೇಜಸಃ ಪರಸ್ಯಾಂ ದೇವತಾಯಾಂ ಲಯಃ ಇತ್ಯುಕ್ತತ್ವಾತ್ ಭೂತಸ್ಯ ಲಯಃ ಜೀವಸಹಿತಸ್ಯ ಇಂದ್ರಿಯಾದಿಸಹಿತಸ್ಯ ಇತ್ಯುಕ್ತತ್ವಾತ್ ಪರಸ್ಯಾಂ ದೇವತಾಯಾಂ ಲಯಃ ಇತಿ ಚೇತ್ ಸ್ವರೂಪಲಯಃ ಏವ ಇತಿ ಜ್ಞಾಯತೆ. ಅಯಂ ಚ ಲಯಃ ಇದಂ ಚ ಅಯಂ ಚ ಲಯಃ ಸ್ವರೂಪಲಯಃ ಉತ ಸಂಪತ್ತಿ ಮಾತ್ರಂ ಇತಿ ಸಂಶಯಃ. ಸ್ವರೂಪಲಯಃ ಇತಿ ಪೂರ್ವಃ ಪಕ್ಷಃ. ತಾದೃಶಸ್ಯ ತಸ್ಯ ತೇಜಸಃ ಭೂತಾಂತರ ಸಂಸೃಷ್ಟಸ್ಯ ಪರಸ್ಯಾಂ ದೇವತಾಯಾಂ ಇತ್ಯುಕ್ತತ್ವಾತ್ ಸ್ವರೂಪಲಯಃ ಏವ ಉಚ್ಯತೆ ಯತ್ರ ಇತಿ ಆಪಾತತಃ ಪೂರ್ವಪಕ್ಷಿಣಾಂ ಅಭಿಪ್ರಾಯಃ. ಅತಃ ಅತ್ರ ಸಂಶಯ ಸ್ವರೂಪಂ ಪ್ರದರ್ಶಯತಿ. ಕಿಂ ಸ್ವರೂಪಲಯಃ ಉತ ಅವಿಭಾಗಾಪತ್ತಿ ಮಾತ್ರಂ. ವಿಭಾಗಃ ನ ಭವತಿ, ಕೇವಲಂ ಸಂಯೋಗಃ. ಸಂಪತ್ತಿಃ ಇತ್ಯರ್ಥಃ. ಸಂಪತ್ತಿಃ ಇತಿ ಚೇತ್ ತತ್ ವಿಭಕ್ತಮಪಿ ಭವಿತುಮರ್ಹತಿ. ಸಂಪದ್ಯತೆ ವಿಭಜ್ಯತೆ इति वक्तुं शक्यत्वात्. परन्तु तेजः परस्यां देवतायाम् इत्युक्तत्वात् स्वकीय कारणे एव सम्पत्तिः अत्र उच्यते. कारणे एव सम्पत्तिः इति चेत् कारणे एव लयः, कारणे एव लयः इत्येवं रूपेण भवति चेत् तत् सम्पत्तिमात्रं न भवति, स्वरूपेणैव तत्र लयः. सर्वत्रापि कारणे लयः भवति चेत् स्वरूपे लयो भवति. यथा मृद्रूपमेव प्राप्नोति घटः नाशानन्तरं, तदानीं मृद्रूपतां प्राप्नोति चेत् कारणे लयः इति चेत् स्वरूपापत्तिः इत्यर्थः. अतः यत्र क्वापि कारणे लयः उच्यते तत् स्वरूपलयमेव प्राप्नोति खलु. अत्रापि कारणमिति चेत् सामान्यं कारणमपि न, अपि तु उपादानकारणम्. अतः उपादानकारणत्वात् परदेवतायां तस्य लयः इति चेत् परदेवतायाम् उपादानकारणे लयः, अतः स्वरूपलयः इति पूर्वपक्षिणाम् आशयः.
अतः स्वरूपलय इत्येव युक्तमिति पूर्वपक्षे प्राप्ते सिद्धान्तयति किमिति अविभागः अविभागापत्तिमात्रं केवलं सम्पद्यते इत्युक्तं सम्पत्तिमात्रं स्वरूपलयः नास्ति विभक्तं न भवति तथा तत्र भवति इत्यर्थः न तु स्वरूपलयः कुतः अविभागः अपृथग्भावापत्तिमात्रम् कुतः वचनात् तदेव उपपादयति विदुषः उत्क्रान्तिवेलायां विद्यासामर्थ्यात् आविर्भूते परे परदेवताः परपर्यायभूते परे ब्रह्मणि उत्क्रान्तिवेलायां विद्यासामर्थ्यात् विद्यामाहात्म्यात् आविर्भूते परे परदेवता पर्यायभूते परे ब्रह्मणि परे चेत् परे ब्रह्मणि तानि तेजः प्रभृतीनि निखिलानि भूतानि जीवसहितानि परिष्वक्तानि इंद्रियाणि अपि वर्तन्ते खलु वागादि इंद्रियाणि भूतानि च सम्पद्यन्ते परिष्वक्तानि भवन्ति सम्परिष्वक्तानि भवन्ति सम्यक् तस्मिन् संयुक्तानि भवन्ति यथा विभागः न भवेत् तथा संयोगं प्राप्नोति इत्यर्थः स्वरूपापत्तिः न एतत् सर्वं परदेवता स्वरूपं न प्राप्तुं शक्नोति यतोहि इमानि इन्द्रियाणि इमानि भूतानि अयञ्च जीवः जीवः कथं परदेवतायां लीनो भवति इति चेत् परदेवता स्वरूपः कथं भवितुमर्हति तदपि भूतपरिष्वक्तो जीवः इन्द्रियादिसहितो जीवः अतः तत्र परदेवतायां लीनो भवति इति चेत् अविभागरूपतां प्राप्नोति विभक्तो न भवति तथा तत्र समावेशं प्राप्नोति इत्यर्थः यथा तन्तुः पटे पटाद् विभक्तो न भवति तथा पटे लीनो भवति तथा अविभागापत्तिः यदि तन्तुः पटाद् विभक्तो भवति तर्हि पटः नष्टः तथा लीनो भवति नाम अविभागापत्तिमात्रं स्वरूपलयः न तथा वदति पृथग् व्यवहार अनर्हतया सम्पद्यन्ते पृथग् व्यवहारः एव न भवेत् तथा ऐक्यं प्राप्नोति पृथग् व्यवहारः एव न भवेत् तथा ऐक्यं प्राप्नोति इत्यस्य स्वरूपलयः इति तु वक्तुं न शक्यते कथमपि जीवस्वरूपः परदेवः न भवति इन्द्रियादिस्वरूपः परदेवः न भवति भूतादिस्वरूपः परदेवः न भवति भूतादिशरीरः इन्द्रियादिशरीरः जीवशरीरः परमात्मा भवितुमर्हति न तु जीव एव परः इन्द्रियादिः एव परः आहोस्मित् भूतान्येव परः न कथमपि भवितुमर्हति अतः स्वरूपलयः इत्याकारकः अत्र
न अभिप्रेतः विभाग अनर्हावस्था एव अविभागः अतः वृत्तिलयमात्रम् इति तात्पर्यम्। यदा च सृष्टिः तदानीं एतस्मात् पृथक् भूत्वा एषः बहिरपि आयाति विस्तारमपि प्राप्नोति। तदेव विस्तारः शरीरविस्तारः इत्येवं रूपेण सिद्धान्ते प्रतिपाद्यते। अतः भूतानि च पृथक् व्यवहार अनर्हतया सम्पद्यन्ते न तु स्वरूपेण लीयन्ते। तदेव आह श्रुतिः तेजः परस्यां देवतायाम्। कथं तेजः परस्यां देवतायाम् इत्येतत् स्वरूपलयः न अपितु केवलं सम्पत्तिमात्रम् अविभागसम्पत्तिमात्रम् इत्येवं रूपेण कथमुच्यते चेत् वचनात् नन्वस्याः सम्पत्तिशब्दानुपलम्भात् कथमेव निर्णीयते। अत्र तु सम्पद्यन्ते इति नास्ति। तेजः परस्यां देवतायाम् इत्येव अस्ति। सम्पत्तिमात्रमिति कथमुच्यते? लयः किमर्थं न भवति? यद् वचनमस्ति सम्पद्यते इति वचनमेव वर्तते तत्र। कथं वर्तते? एषः मन्त्रः यत्र आयाति छान्दोग्योपनिषदि षष्ठप्रपाठके अष्टमे अनुवाके मन्त्रः स एव षष्ठः एव मन्त्रः। तेजः परस्यां देवतायामित्युत्तरवाक्ये वाङ्मनसि सम्पद्यते इत्यस्ति। वाङ्मनसि सम्पद्यते इत्युक्त्वा एव खलु एतदुच्यते। पूर्ववाक्यात् सम्पत्तिशब्दः स्वीक्रियते। वाङ्मनसि सम्पद्यते इत्याद्युक्त्वा अनन्तरं तेजः परस्यां देवतायाम् इत्युक्तत्वात् तेजः परस्यां देवतायां सम्पद्यते इत्याकारकं वचनं वाङ्मनसि सम्पद्यते इत्याकारकात् वाक्यखण्डात् अपकृष्यते, अनुषङ्गः क्रियते। उत्तरवाक्यात् स्वीक्रियते, अतः अनुषङ्गः क्रियते। अतः संसर्गमात्रवाचकस्य एकस्य सम्पत्तिशब्दस्य अर्थान्तरत्वे प्रमाणाभावः। सम्पद्यते इत्येव वचनमस्ति अग्रे, अतः तत्रैव अत्र अनुषज्यते। यदि अनुषज्यते एकत्र सम्पत्तिशब्दस्य संयोगमात्रं सम्पत्तिमात्रं वृत्तिलयः इत्येवं रूपेण, अपरत्र सम्पत्तिशब्दस्य स्वरूपलयः इत्येवं रूपेण कथमुच्यते? एकस्यैव शब्दस्य अर्थद्वयकल्पनम् एकस्मिन्नेव वाक्ये युक्तमपि न भवितुमर्हति। अतः सम्पत्तिः संसर्गमात्रं वक्ति। संसर्गमात्रवाचकस्य एकस्यैव अस्य सम्पत्तिशब्दस्य अर्थान्तरत्वे प्रमाणाभावात्, अन्यार्थकल्पने प्रमाणाभावात्, स्वरूपलयरूप अर्थकल्पने प्रमाणाभावात् एवं निर्णीयते। अत्र सम्पत्तिः अविभागः एव। अत्र सम्पत्तिः वृत्तिलयरूपः एव, स्वरूपलयरूपः नास्ति। एवञ्च सति सुषुप्तिप्रलयोः यथान्तर्यामिणा सह सम्पत्त्याः जीवः सुषुप्तिसमये लयं प्राप्नोति।
लयं प्राप्नोति चेत् कोऽर्थः स्वरूपलयं न प्राप्नोति। स्वरूपलयं प्राप्नोति चेत् पुनरागन्तुं न शक्नोति, जागृतावस्थायां बहिरायाति। अतः तत्र वृत्तिलयः एव, न तु स्वरूपलयः। अतः अंतर्यामिणा सह संपत्तिः, अंतर्यामी सह परमपुरुषः, तेन सह संपत्तिः। सुषुप्त्याौ यथा तथैव प्रलयेपि, प्रलयेपि एषः अंतर्यामिणा सह लयं प्राप्नोति जीवः। यदा सुषुप्तौ अंतर्यामिणा परमपुरुषेण सह रूपं लयं प्राप्नोति, एवञ्च प्रलयावस्थायामपि एषः जीवः परमपुरुषे एव लीनो भवति, वृत्तिलयं प्राप्नोति, सम्पत्तिमात्रं प्राप्नोति। अविभागः यथा विभागः यथा न भवेत् तथा सम्पत्तिं प्राप्नोति। पृथक् वचन अर्होपि न भवति तथा सम्पत्तिं प्राप्नोति। लयं न प्राप्नोति, स्वरूपलयं न प्राप्नोति। स्वरूपलयः चेत् तदानीं जीव एव परं ब्रह्म इत्येवं रूपेण भवेत्। अचेतनवस्तुजातमेव परं ब्रह्म इत्येवं रूपेण भवेत्। ऐक्यतां प्राप्नोति, एकवद्भावं प्राप्नोति, सम्पत्तिमात्रं प्राप्नोति, अविभागेन सम्पत्तिं प्राप्नोति। पृथग् नाम रूप अनर्ह दशापन्नो भवति। प्रलये परमपुरुषे कारणे लीनो भवति इति चेत् पृथग् व्यवहार अर्हो न भवति। नित्यमपि सुषुप्तिवेलायाम् अंतर्यामिणा सह लीनो भवति, नाम रूप विभाग अनर्हो भवति। स्वां स्वयमपि न जानाति तथा लीनो भवति। विभाग अनर्हो अनर्हतया लीनो भवति। अतएव सुप्तोत्थितः सुखमहमस्वाप्स्वम् न किञ्चिदवेदिषम् इति वक्ति। तदानीं स्वरूपलयः नास्ति। स्वरूपलयः चेत् तदानीं बहिरेव नागच्छेत्। बहिरायाति, जागृतावस्थायां बहिर्मुखो भवति। यतोहि सः स्वरूपलयः नासीत्, अपि तु अविभागावस्थरूपेण स्थितिः इति आसीत्। अतः वाङ्मनसि सम्पद्यते इत्यत्र विद्यमानं सम्पत्तिवचनम् अनुकृष्य अत्य अन्वयादिकं कर्तव्यं। तेजः परस्यां देवतायां सम्पद्यते। अतः स्वरूपलयः तत्र परस्यां देवतायां नोच्यते, प्रत्युत वृत्तिलयः एव उच्यते। तथा अंतर्यामिणा सह सम्पत्त्याः किं भवति? सुख उपभोगापगम विश्रामः। अंतर्यामिणा सह एषः जीवः लीनो भवति। किं प्राप्नोति तदानीं? सुख दुःख उपभोग विश्रामः भवति। सुखमपि न भुङ्क्ते, दुःखमपि न भुङ्क्ते, आनन्देन तत्र लीनो भवति। पुनः यदा जागृतावस्थायां बहिरायाति तदानीं सुखं दुःखं यत्किमपि आरब्धं भवति। तथैव प्रलयावस्थायां परमपुरुषे लीनो भवति।
तदानीं सुखं दुःखं किमपि न भवेत् तथा तत्र भवति। यदा च पुनः सृष्टिक्रमे सृष्टो भवति तदानीं सर्जनादेव आरम्भः सुखदुःखादि उपभोगः। तथा उत्क्रान्तिवेलायामपि मनःप्रभृतिवत् तस्य यथा मनःप्रभृति इन्द्रियादीनि वृत्तिलयं प्राप्नोति तथैव जीवः अपि केवलं वृत्तिलयमेव प्राप्नोति इत्यर्थः। वृत्तिलयरूपं प्राप्नोति चेत् वृत्तिलयरूपविश्रामः एव। यदा च सृष्टिः तदानीं पुनः आयाति कर्मानुगुणं सुखदुःख उपभोगः अपि आरब्धो भवति। अतः तेजः परस्यां देवतायाम् इत्यत्रापि वृत्तिलयरूपविश्रामः एव न तु स्वरूपलयरूपविश्रामः। तानि परे तथा ह्याः विभागो वचनात् इति सूत्रद्वयात्मकम् इदं वागादिलयाधिकरणं सम्पूर्णम्।